सर्वत्र गोविंद नाम संकीर्तनं गोविंद गोविंद। ओम श्री गुरुभ्यो नमः। इति श्रीमद्भागवत महापुराणं दशमस्कन्धः अथ षट्पञ्चाशत्तमोऽध्यायः। श्रीशुक उवाच सत्राजितस्वतनयां कृष्णाय कृतकिल्बिषः स्यमन्तकेन मणिना स्वयमुद्यम्य दत्तवान्। राजोवाच सत्राजितः किमकरोत् ब्रह्मन् कृष्णस्य किल्बिषम् स्यमन्तकः कुतस्तस्य कस्माद्दत्ता सुता हरेः। श्रीशुक उवाच आसीत् सत्राजितः सूर्यो भक्तस्य परमः सखा प्रीतस्तस्मै मणिं प्रादात् सूर्यस्तुष्टस्य मन्तकम् स तं बिभ्रन्मणिं कण्ठे भ्राजमानो यथा रविः प्रविष्टो द्वारकां राजन् तेजसा नोपलक्षितः तं विलोक्य जना दूरात् तेजसा मुष्टदृष्टयः दीव्यतेक्षैर्भगवती शशंसुः सूर्यशङ्किताः नारायण नमस्तेस्तु शङ्खचक्रगदाधर दामोदरारविन्दाक्ष गोविन्द यदुनन्दन एष आयाति सविता त्वां दिदृक्षोर्जगत्पते मुष्णन् गभस्ति चक्रेण नृणां चक्षुंषि दिग्मगुः नन्वन् विच्छन्ति ते मार्गं त्रिलोक्यां विबुधर्षभाः ज्ञात्वाद्य गूढं यदुषु द्रष्टुं त्वां यात्यजः प्रभो। श्रीशुक उवाच निशम्य बालवचनं प्रहस्याम्बुजलोचनः प्राहनासौ रविर्देवः सत्राजिन्मणिना ज्वलन्। सत्राजित् स्वगृहं श्रीमत् कृतकौतुकमङ्गलं प्रविश्य देवसदने मणिं विप्रैर्न्यवेशयत् दिने दिने स्वर्णभारान् अष्टौ सृजति प्रभो दुर्भिक्षमार्यरिष्टानि सर्पाधिव्याधयो शुभाः न सन्ति मायिनस्तत्र यत्रास्तेभ्यर्चितो मणिः स याचितो मणिं क्वापि यदुराजाय शौरिणा नैवार्तकामुखः प्रादाद् याज्ञाभङ्गमतर्कयन् तमेकदा मणिं कण्ठे प्रतिमुच्य महाप्रभं प्रसेनो हयमारुह्य मृगयां व्यचरद्वने प्रसेनं सहयं हत्वा मणिमाच्छिद्य केसरी गिरिं विषञ्जाम्भवता निहतो मणिमिच्छता सोऽपि चक्रे कुमारस्य मणिं क्रीडनकं विले अपश्यन् भ्रातरं भ्राता सत्राजित् पर्यतप्यत प्रायः कृष्णेन निहतो मणिग्रीवो वनं गतः भ्राता ममेति तच्छ्रुत्वा कर्णे कर्णे जपञ्जनाः भगवांस्तद्वुपश्रुत्य दुर्यशो लिप्तमात्मनि मार्ष्टुं प्रसेन पदवीम् अन्वपद्यत नागरैः हतं प्रसेनमश्वं च वीक्ष्य केसरिना वने तं चाद्रिपृष्ठे निहतं ऋक्षेण ददृशोर्जनाः ऋक्षराजबिलं भीमम् अन्धेन तमसा वृतं एको विवेश भगवान् अवस्थाप्य बहिः प्रजाः तत्र दृष्ट्वा मणिश्रेष्ठं बालक्रीडनकं कृतं हर्तुं कृतमतिस्तस्मिन् अवतस्तेर्भकान्तिके तमपूर्वं नरं दृष्ट्वा दात्री चुक्रोश भीतवत् तच्छ्रुत्वाभ्यद्रवद्क्रुद्धो जाम्बवान् बलिनाम्बरः स वै भगवता तेन युयुधे स्वामिनात्मनः पुरुषं प्राकृतं मत्वा
कुपितो नानुभाववित् द्वन्द्वयुद्धं सुतुमुलम् उभयोर्विजिगीषतोः आयुधाश्मतृमैर्दोर्भिः क्रव्यार्तेष्येनयोरिव आसीत् तदष्टाविंशाहम् इतरेतरमुष्टिभिः वज्रनिष्पेषपरुषैः अविश्रममहर्निशम् कृष्णमुष्टिविनिष्पात निष्पिष्टाङ्गोरुबन्धनः क्षीणसत्त्वस्विन्नगात्रः तमाघातीव विस्मितः जाने त्वां सर्वभूतां प्राणवोजस्सगोबलं विष्णुं पुराणपुरुषं प्रभविष्णुमधीश्वरं त्वं हि विश्वसृजां स्रष्टा सृज्यानामपि यच्च सत् कालः कलयतां ईशः पर आत्मा ततात्मनां यस्येष दुत्कलितरोषकटाक्षमोक्षैः वर्तमादिशक्षुभितनक्रतिमिङ्गिलोब्धिः सेतुः कृतस्वयश उज्ज्वलिताचलङ्का रक्षः क्षीरांसि भुवि पेतिरिषु क्षतानि इति विज्ञातविज्ञानं वृक्षराजानमच्युतः व्याजहार महाराज भगवान् देवकीसुतः अभिमृश्यारविन्दाक्षः पाणिना शङ्करेण तं कृपया परया भक्तं प्रेमगम्भीरया गिरा मणिहेतोरिह प्राप्ता वयमृक्षपते बिलं मिथ्याभिशापं प्रमृजन् आत्मनो मणिनामुना इत्युक्तस्वां दुहितरं कन्यां जाम्बवतीं मुदा अर्हणार्थं समनिना कृष्णायोपजहारः अदृष्ट्वा निर्गमं शौरेः प्रविष्टस्य बिलं जनाः प्रतीक्ष्य द्वादशाहानि दुःखिता स्वपुरं ययुः निशम्य देवकी देवी रुक्मिण्यानकदुन्दुभिः सुहृदो ज्ञातयो शोचन् बिलात् कृष्णमनिर्गतं सत्राजितं शपन्तस्ते दुःखिता द्वारकौकसः उपतस्तुर्महामायां दुर्गां कृष्णोपलब्धये तेषां तु देव्युपस्थानात् प्रत्यादिष्टाशिषा स च प्रादुर्बभूव सिद्धार्थः सदारो हर्षयन् हरिः उपलभ्य हृषीकेशं मृतं पुनरिवागतं सह पत्न्या मणिग्रीवं सर्वे जातमहोत्सवाः सत्राजितं समाहूय सभायां राजसन्निधौ प्राप्तिं चाज्ञाय भगवान् मणिं तस्मै न्यवेदयत् स चातिव्रीडितो रत्नं गृहीत्वा वाङ्मुखस्ततः अनुतप्यमानो भवनम् अगमत् स्वेन पाप्मना सोऽनुध्यायन्स्तदेवाघं बलवद्विग्रहाकुलः कथं मृजाम्यात्मरजः प्रसीदेत्वाच्युतः कथं किं कृत्वा साधु महीयं स्यात् न शभेतु वा जनो यथा अदीर्घदर्शनं क्षुद्रं मूढं द्रविणलोलुपं दास्ये दुहितरं तस्मै स्त्रीरत्नं रत्नम् एव च उपायोऽयं समीचीनः तस्य शान्तिर्न चान्यता एवं व्यवसितो बुद्ध्या सत्राजित् स्वसुतां शुभां मणिं च स्वयमुद्यम्य कृष्णायोपजगारः तां सत्यभामां भगवान् उपयेमे यथा विधि बहुभिर्याचितां शील रूपौदार्यगुणान्वितां भगवानाहनमणिं प्रतीक्षामो वयं नृप तवास्तां देवभक्तस्य
वयं च फलभागिनः। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे स्यमन्तक उपाख्याने षट्पञ्चाशत्तमोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीगुरुभ्यो नमः। इति श्रीमद्भागवत महापुराणं दशमस्कन्धः अथ सप्तपञ्चाशत्तमोऽध्यायः। श्रीशुक उवाच विज्ञातार्थोऽपि गोविन्दो दग्धानाकर्ण्य पाण्डवान् कुन्तीं च कुल्यकर्णी सह रामो ययौ कुरुन् भीष्मं कृपं सविदुरं गान्धारीं द्रोणम् एव च तुल्यदुःखौ च संगम्य हा कष्टम् इति होचतुः लब्ध्वैतदन्तरं राजन् शतधन्वानम् ऊचतुः अक्रूरकृतवर्माणौ मणिः कस्मान्न गृह्यते योऽस्मभ्यं सम्प्रतिश्रुत्य कन्यारत्नं विगर्ह्यनः कृष्णायादान्न सत्राजित् कस्माद् भ्रातरम् अन्वियात् एवं भिन्नमतिस्ताभ्यां सत्राजितमसत्तमः शयानमवधिलोभात् स पापः क्षीणजीवितः स्त्रीणां विक्रोशमाणानां ग्रन्थतीनामनाथवत् हत्वा पशुन् सौनिकवत् मणिमाधाय जग्मिवान् सत्यभामा च पितरं हतं वीक्ष शुचार्पिता व्यलपत्ता तथातीति हा हतास्मीति मुह्यति तैलद्रोण्यामृतं प्रास्य जगाम गजसाह्वयं कृष्णाय विदितार्थाय तप्ता चक्यौ पितुर्वदं तदा कर्ण्येश्वरौ राजन् अनुसृत्य नृलोकताम् अहो नः परमं कष्टम् इत्यस्राक्षो विलेपतुः आगत्य भगवान्स्तस्मात् सभार्यः साग्रजः पुरं शतधन्वानमारेभे हन्तुं हर्तुं मणिं ततः सोऽपि कृष्णोद्यमं ज्ञात्वा भीतः प्राणपरीप्सया साहाय्ये कृतवर्माणम् अयाचत स चाब्रवीत् नाहम् ईश्वरयोः कुर्यां हेलनं रामकृष्णयोः को नु क्षेमाय कल्पेत तयोर्वृजनमाचरन् कंसः सहानुगोपीतो यद्वेषात् याजितश्रिया जरासन्धः सप्तदश संयुगान् विरतो गतः प्रत्याख्यातः स चाक्रूरं पार्ष्णिग्राहमयाचत सोऽप्याह को विरुध्येत विद्वान् ईश्वरयोर्बलं य इदं लीलया विश्वं सृजत्यवति हन्ति च चेष्टां विश्वसृजो यस्य न विदुर्मोहिता जया यः सप्तहायनः शैलम् उत्पाट्यैकेन पाणिना दधार लीलया बाल उच्चिलीन्द्रमिवार्भकः नमस्तस्मै भगवते कृष्णाय अद्भुतकर्मणे अनन्तायादिभूताय कूटस्थायात्मने नमः। प्रत्याख्यातः स तेनापि शतधन्वा महामनिं तस्मिन् यस्याश्वमारुह्य शतयोजनगम्ययो गरुडध्वजमारुह्य रतं रामजनार्दनौ अन्वयातां महावेगैः अश्वैराजन् गुरुद्रुहम् मिथिलायाम् उपवने विसृज्य पतितं हयं पद्भ्यामधावत् सन्त्रस्तः कृष्णोऽप्यन्वद्रवदृशा पदातेर्भगवांस्तस्य पदातिस्तिग्मनेमिना
चक्रेण शिर उत्कृत्य वाससो व्यचिनोन्मणिम् अलब्धमणिरागत्य कृष्णाहाग्रजान्तिकं वृताहतशतधनुः मणिस्तत्र न विद्यते तथाह बलो नूनं स मणिशतधन्वना कस्मिंश्चित् पुरुषेण्यस्तः तमन्वेषपुरं व्रज अहं विदेहमिच्छामि द्रष्टुं प्रियतमं मम इत्युक्त्वा मिथिलां राजन् विवेश यदुनन्दनः तं दृष्ट्वा सहसोत्थाय मैथिलः प्रीतमानसः अर्हयामास विधिवद् अर्हणीयं समर्हणैः उवास तस्यां कतिचित् मिथिलायां समाविभुः मानितः प्रीतियुक्तेन जनकेन महात्मना ततो शिक्षद्गदां काले दार्धराष्ट्रः सुयोधनः केशवो द्वारकामेत्य निधनं शतधन्वनः अप्राप्तिं च मनेः प्राह प्रियायाः प्रियकृद्विभुः ततः स कारयामास क्रियाबन्धोर्हतस्य वै साकं सुहृद्भिर्भगवान् यायास्युः साम्परायिकाः अक्रूरकृतवर्मा च श्रुत्वा शतधनोर्वधं व्यूषतोर्भयवित्रस्तो द्वारकाया प्रयोजकौ अक्रूरे प्रोषिते अरिष्टानि आसन् वै द्वारकौकसां शारीरामानसास्तापा मुहुर्दैविकभौतिकाः इत्यङ्गोपदिशन्त्येके विस्मृत्य प्रागुदाहृतं मुनिवासनिवासे किं घटेतारिष्टदर्शनं देवे वर्षति काशीशः श्वपल्कायागताय वै स्वसुतां गान्धिनीं प्रादात् ततो वर्षत् स्म काशीषु तत्सुतस्तत्प्रभावोऽसौ अक्रूरो यत्र यत्र देवोऽभिवर्षते तत्र नोपतापानमारिकाः इति वृद्धवच श्रुत्वा नैतावद्येह कारणम् इति मत्वा समानाय प्राहाक्रूरं जनार्दनः पूजयित्वाभिभाषीणं कथयित्वा प्रियाः कथाः विज्ञाता किल चित्तज्ञः स्मयमान उवाचः ननु दानपतिन्यस्तः त्वय्यास्ते शतधन्वनां स्यमन्तको मनिश्रीमान् विदितः पूर्वमेव नः सत्राजितो न पत्न्यत्वाद् गृह्णीयुर्दुहितो सुताः दायं निनीयापः पिण्डान् विमुच्यर्णं च शेषितं तथापि दुर्धरस्त्वन्यैः त्वय्यास्तां सुवृते मणिः किन्तु मामग्रजः सम्यङ् न प्रज्ञेति मणिं प्रति दर्शयस्व महाभाग बन्धूनां शान्तिमावह अव्युच्छिन्नामकास्तेभ्य वर्तन्ते रुक्मवेदयः एवं सामविरालब्धः श्वपल्कतनयो मणिम् आदाय वाससाच्छन्नं ददौ सूर्यसमप्रभं स्यमन्तकं दर्शयित्वा ज्ञातिभ्यो रज आत्मनः विमृज्य मणिना भूयः तस्मै प्रत्यर्पयत् प्रभुः यस्वेतद्भगवत ईश्वरस्य विष्णोः वीर्याढ्यं वृजिनगरं सुमङ्गलं च आख्यानं पठति शृणोत्यनुस्मरेद्वा दुष्कीर्तिं दुरितमपोहि याति शान्तिम् ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे स्यमन्तकोपाख्याने
सप्तपञ्चाशत्तमोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीगुरुभ्यो नमः। इति श्रीमद्भागवतमहापुराणं दशमस्कन्धः अथ अष्टपञ्चाशत्तमोऽध्यायः। श्रीशुक उवाच एकदा पाण्डवान् द्रष्टुं प्रतीतान् पुरुषोत्तमः इन्द्रप्रस्थं गतः श्रीमान् युयुधानादिभिर्वृतः। दृष्ट्वा तमागतं पार्था मुकुन्दमखिलेश्वरम् उत्तस्तुर्युगपद्वीरागा प्राणामुख्यमिवागतम्। परिष्वज्याच्युतं वीरा अङ्गसङ्गहतेन सह सानुरागस्मितं वक्त्रं वीक्ष्य तस्य मुदं ययुः। युधिष्ठिरस्य भीमस्य कृत्वा पादाभिवन्दनं फाल्गुनं परिरभ्यात यमाभ्यां चाभिवन्दितः। परमासनासीनं कृष्णा कृष्णमनिन्दिता नवोढाव्रीडिता किञ्चित् शनैरेत्याभ्यवन्दत। तथैव सात्यकिः पार्थैः पूजितश्चाभिवन्दितः। निशसाधासनेन्ये च पूजिताः पर्युपासत। पृतां समागत्य कृताभिवादनः तयातिहार्तार्द्र दृशाभिरम्बितः। आपृष्टवांस्तां कुशलं सहस्नुषां पितृष्वसारं परिपृष्टबान्धवः। तमाह प्रेम वैक्लव्य रुद्धकण्ठाश्रुलोचना स्मरन्ति तान् बहून् क्लेशान् क्लेशापायात्मदर्शनम्। तदैव कुशलं नो भूत् सनातास्ते कृता वयं ज्ञातिन्न स्मरता कृष्ण भ्राता मे प्रेषितस्त्वया। न तेस्ति स्वपरभ्रान्तिः विश्वस्य सुहृदात्मनः तथापि स्मरतां शश्वत् क्लेशान् हंसि हृदि स्थितः। युधिष्ठिर उवाच किं न आचरितं श्रेयो न वेदाहमधीश्वर। योगेश्वराणां दुर्दर्शो यन्नो दृष्टः कुमेधसाम्। इति वै वार्षिकान् मासान् राज्ञा सोऽभ्यर्थितः सुखं जनयन्नयनानन्दम्। इन्द्रप्रस्थौकसां विभुः एकदा रथमारुह्य विजयो वानरध्वजं गाण्डीवं धनुराधाय तूणोच्चाक्ष्य सायकौ साकं कृष्णेन सन्नद्धो विहर्तुं विपिनं महत्। बहुव्याळमृगाकीर्णं प्राविशत् परवीरः तत्राविद्यच्चरैर्व्याघ्रान् सूकरान् महिषान् रुरून् शरभान् गवयान् खड्गान् हरिणान् च शशल्लकान्। तान्निन्युः किङ्करा राज्ञे मेध्यान् पर्वण्युपागते। तृट्परीतः परिश्रान्तो बीभत्सुर्यमुनामघात्। तत्रोपस्पृश्य विशदं पीत्वा वारिमगारतो कृष्णौ ददृशतुः कन्यां चरन्तीं चारुदर्शनां। तामासाद्यवरारोहां सुद्विजां रुचिराननां पप्रच्छ प्रेषितः सख्या फाल्गुनः प्रमदोत्तमां। का त्वं कस्यासि शुश्रोणि कुतोऽसि किं चिकीर्षसि। मन्ये त्वां पतिमिच्छन्तीं सर्वं कथय शोभने। कालिन्द्युवाच अहं देवस्य सवितुः दुहिता पतिमिच्छति विष्णुं वरेण्यं वरदं तपः परममास्थिता। नान्यं पतिं वृणे वीर तमृते श्रीनिकेतनं। तुष्यतां मे स भगवान् मुकुन्दो नाथ संश्रयः। कालिन्दीति समाख्याता वसामि यमुना जले
निर्मिते भवने पित्रा यावदच्युतदर्शनं तथावदतु गुटाकेशो वासुदेवाय सोपितां रथमारोप्य तद्विद्वान् धर्मराजमुपागमत् यदैव कृष्णः सन्दिष्टः पार्थानां परमाद्भुतं कारयामास नगरं विचित्रं विश्वकर्मणा भगवांस्तत्र निवसन् स्वानां प्रियचिकीर्षया अग्नये काण्डवं दातुम् अर्जुनस्यास सारथिः सोऽग्निस्तुष्टो धनुरदाध अयान् श्वेतान् रतं नृप अर्जुनायाक्षयौ तूनौ वर्म चाभेद्यमस्त्रिभिः मयश्च मोचितो वह्नेः सभां सख्य उपाहरत् यस्मिन् दुर्योधनस्यासीत् जलस्थलदृशिभ्रमः स तेन समनुज्ञातः सुहृद्भिश्चानुमोदितः आययौ द्वारकाम्बूयः सात्यकी प्रमुखैर्वृतः अतोपयेमे काळिन्दिं सुपुण्यवृक्षवूर्जिते वितन्वन् परमानन्दं स्वानां परममङ्गलं विन्दानुविन्दावावन्त्यौ दुर्योधनवशानुगौ स्वयंवरे स्वभगिनीं कृष्णे सक्तां न्यषेधतां राजादिदेव्यास्तनयां मित्रविन्दां पितृष्वसुः प्रसह्य कृतवान् कृष्णो राजन् राज्ञां प्रपश्यतां नग्नजिन्नाम कौसल्य आसीद् राजातिधार्मिकः तस्य सत्याभवत् कन्या देवी नाग्नजिती नृप न तां शेकुर्नृपावोढुम् अजित्वा सप्त गोवृषान् तीक्ष्णशृङ्गान् सुदुर्धर्षान् वीरगन्धासहान् कलान् तां श्रुत्वा वृषजिल्लभ्यां भगवान् सात्वतां पतिः जगाम कौसल्यपुरं सैन्येन महतावृतः स कोसलपतिः प्रीतः प्रत्युत्थानासनादिभिः अर्हनेनापि गुरुणा पूजयन् प्रतिनन्दितः वरं विलोक्याभिमतं समागतं नरेन्द्रकन्या चकमे रमापतिं भूयादयं मे पतिराशिषो मलाः करोतु सत्या यदि मे धृतो व्रतैः यत्पादपङ्कजरजः शिरसा बिभर्ति श्रीरब्जजक्सगिरिश सगलोकपालैः लीलातनुस्वकृतसेतुपरीप्सशेषः काले दधत्स भगवान् मम केन तुष्येत् अर्चितं पुनरित्याग नारायण जगत्पते आत्मानन्देन पूर्णस्य करवाणी किमल्पकः श्रीशुक उवाच तमाग भगवान् हृष्टः कृतासन परिग्रहः मेघगम्भीरया वाचा सस्मितं कुरु नन्दन। श्री भगवान् उवाच नरेन्द्रयाज्ञा कविभिर्विगर्हिता राजन्यबन्धोर्निजधर्मवर्तिनः तथापि याचे तव सौहृदेच्छया कन्यां त्वदीयां न हि शुल्कदावयम्। राजोवाच कोऽन्यस्तेभ्यधिको नाथ कन्यावरैः गुणैकधाम्नो यस्याङ्गे श्रीर्वसज्ञानपायिनी किं त्वस्माभिः कृतः पूर्वं समयः सात्वतर्षभ पुंसां वीर्यपरीक्षार्थं कन्यावरपरीप्सयां सप्तैते गोवृषा वीर दुर्दान्ता दुरवग्रहाः एतैर्भग्नासु बहवो भिन्नगात्रा नृपात्मजाः यदि मे निगृहीता स्युः
त्वयैव यदुनन्दन वरो भवानभिमतो दुहितुर्मे श्रियः पते। एवं समयमाकर्ण्य बद्ध्वा परिकरं प्रभुः आत्मानं सप्तधा कृत्वा न्यगृह्णालीलयैव तान् बद्ध्वा तान् धामभिशौरिः भग्नदर्पान् हतोजसः व्यकर्षलीलया बद्धान् बालो दारुमयान्यताम्। ततः प्रीतः सुतां राजा ददो कृष्णाय विस्मितः तां प्रत्यगृह्णाद् भगवान् विधिवत् सदृशीं प्रभुः। राजपत्न्यश्च दुहितुः कृष्णं लब्ध्वा प्रियं पतिं लेभिरे परमानन्दं जातश्च परमोत्सवः। शङ्खपेर्यानकानेदुः गीतवाद्यद्विजाशिषः नरा नार्यः प्रमुदिताः सुवासस्रगलङ्कृताः। दशधेनुसहस्राणि पारिबर्गमदाद्विभुः युवतीनां त्रिसाहस्रं निष्कग्रीवसुवाससां नवनागसहस्राणि नागाच्छतगुणान् रतान् रताच्छतगुणान् अश्वान् अश्वाच्छतगुणान् नरान्। दम्पतिरथमारोप्य महत्या सेनया वृतौ स्नेहप्रक्लिन्नहृदयो यापयामास कौसलः। श्रुत्वैतद्रुरुधुर्भूपा नयन्तं पतिकन्यकां भग्नवीर्यासु दुर्मर्षा यदुभिर्गोवृषैः पुराम्। तानस्यतः शरव्रातान् बन्धुप्रियकृतर्जुनः गाण्डीवी कालयामास सिंहः क्षुद्रमृगानिव पारिबर्गमुपागृह्य द्वारकां येत्य सत्यया रेमे यदूनां वृषभो भगवान् देवकीसुतः। श्रुतकीर्ते सुतां भद्राम् उपयेमे पितृष्वसुः कैकेयीं भ्रातृभिर्दत्तां कृष्णसन्तर्दनादिभिः सुतां च मद्राधिपतेः लक्ष्मणां लक्षणैर्युतां स्वयंवरे जगारैकः स सुपर्णः सुधां इव। अन्याश्चैवं विदा भार्याः कृष्णस्यासन् सहस्रशः भौमं हत्वा तन्निरोधाद् आहृताश्चारुदर्शनाः। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे अष्टमहिष्युद्वाहो नाम अष्टपञ्चाशत्तमोऽध्यायः। सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द।